परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम्। वीरेशं तं नमाम्यहम्। गुरु ब्रह्मा गुरु विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। भवतु अल्पम् अवशिष्टं तत्र तृतीय परिच्छेदे तत्र एतावत्पर्यन्तं किञ्चित् इदं ब्रह्मज्ञानं सर्वनाशकं भवतु। ब्रह्मज्ञानस्य कथं नाशः इत्युक्तौ स्वस्य स्वेनैव नाशः इत्येतावत्पर्यन्तम् उक्तं। ब्रह्मज्ञानस्य ब्रह्मज्ञानेनैव नाशः इत्युक्त्वा अथवा भवतु तत्र ब्रह्मज्ञानेन सह अदृष्टादीनामपि नाशकत्वम् अस्तु। यतः ध्वंसस्य प्रतियोगिमात्रजन्यत्वे अतिप्रसङ्गो भवति। अतः ज्ञानेन सह अज्ञानम् अदृष्टादिकमपि तत्र नाशकमिति वक्तुं शक्यते इति ह्यः समाप्तम्। ह्यः सः पक्षः उक्तः। इदानीम् ईषत् भेदः तत्र प्रतिपाद्यते। तत्र पश्यतु, केचित्तु वृत्तिरूपं ब्रह्मज्ञानं न अज्ञानतन्मूलप्रपञ्चनिबर्हकम्। अज्ञानस्य प्रकाश निर्वर्त्यत्वनियमेन जडरूपवृत्ति निवर्त्यत्व अयोगात्। एतावत्पर्यन्तम् अस्माभिः किं प्रतिपादितं? वृत्तिज्ञानेन नाम वृत्तिरूपेण ज्ञानेन अज्ञानस्य निवृत्तिः इति। किन्तु अत्र वदन्ति वृत्तिरूपं ज्ञानं नाम किं? मनोवृत्तिः। मनसः जडत्वात् मनोवृत्तिरूपमपि ज्ञानं जडात्मकं। जडत्वादेव जडेन अज्ञानस्य जडस्य निवृत्तिः न भवति। जडेन जडान्तरस्य निवृत्तिः कथम्? अज्ञानस्य अप्रकाशरूपस्य प्रकाशरूपेण ज्ञानेन निवृत्तिः वक्तव्या खलु। अतः चैतन्येनैव निवृत्तिः, न तु वृत्तिमात्रेण निवृत्तिः। भवतु तर्हि चैतन्यं सर्वदा वर्तते, अनादिचैतन्यं। तर्हि तदा एव अज्ञानस्य निवृत्तिः स्यात्, एतावत्पर्यन्तं निरीक्षा न स्यात् इति तत्र उच्यते। किन्तु तदारूढचैतन्यप्रकाशः तन्निवर्तकः। नाम वृत्त्युपारूढचैतन्यप्रकाशः। केवला वृत्तिः अज्ञाननिवर्तिका नास्ति, केवलं चैतन्यमपि अज्ञाननिवर्तकं न भविष्यति। किन्तु वृत्त्युपारूढं चैतन्यम् अज्ञाननिवर्तकं। नाम अखण्डाकारवृत्तिनिष्ठम् अखण्डाकारवृत्तिप्रतिबिम्बितं चैतन्यं वा अथवा अखण्डाकारवृत्त्यवच्छिन्नं चैतन्यं वा अज्ञाननिवर्तकम् इत्यङ्गीक्रियते। इदानीं भवतु, अस्मिन् पक्षे भवतु। इदानीं किमस्ति? वृत्त्यवच्छिन्न चैतन्येन अज्ञानस्य नाशः, अज्ञानवत् सर्वस्यापि नाम वृत्तेरपि नाशः। तत्र उदाहरणमपि वदन्ति। स्वरूपेण तस्य अज्ञानादिसाक्षितया तद्निवर्तकत्वेपि अखण्डाकारवृत्त्युपारूढस्य तस्य तन्निवर्तकत्वोपपत्तेः। तृणादेर्भासिकाप्येषा सूर्यदीप्तिः तृणं दहेत्, सूर्यकान्तम् उपारुह्य तन्यायं तत्र योजयेत्। नाम अत्र किमस्ति? तृणादेः भासिका सूर्यदीप्तिः। सौरालोकेन तृणादीनां प्रकाशः भवति, तस्य दाहो न भवति। न वा? सूर्यप्रकाशेन तृणदाहः चेत् इदानीं सर्वेषां प्रतिदिनं सर्वेषां तृणानां दाहः भवेत्? नैव भवति। तृणानां प्रकाशिका एव सूर्यदीप्तिः भवति। एवमेव साक्षिचैतन्यम् अज्ञानादीनां प्रकाशकम्। अवगतम्?
साक्षिचैतन्यम् अज्ञानादीनां प्रकाशकं न तु निवर्तकं यथा सूर्यदीप्तिः तथापि सूर्यकान्तमुपारुह्य सूर्यकान्तमणिः इत्युक्तौ मैग्निफैड् ग्लास् तद् उच्यते खलु एवं पश्यन्ति स्थूलं सूक्ष्मं स्थौल्येन द्रष्टुं किञ्चित् मैग्निफैड् ग्लास् भवति खलु तत् सूर्यकान्तमणिः सूर्यकान्तमणिम् उपारुह्य सूर्यदीप्तिः तृणं दहति अम्ब न वा एवं स्थापयित्वा पश्यतु तृणादीनां दाहः भवति नाम नाम केवल सूर्यदीप्त्या तृणादीनां दाहाभावेपि सूर्यकान्तमण्युपारूढ तयैव दीप्त्या उपारूढया तयैव दीप्त्या तृणादीनां दाहः भवति खलु एवमेव साक्षिचैतन्येन अनिवृत्तमपि अज्ञानादिकं वृत्त्युपारूढचैतन्येन निवर्तते इत्यङ्गीक्रियते अवगतं खलु अत्र सन्देहः कोऽपि नास्ति तृणादेर्भासिकाप्येषा सूर्यदीप्तिः तृणं दहेत् सूर्यकान्तम् उपारुह्य किन्तु तन्न्यायं तत्र योजयेत् ब्रह्मज्ञानस्थलेपि योजनीयम् इत्यभियुक्तोक्तेः एवञ्च एतावत्पर्यन्तम् अवगतं खलु प्रपञ्चनाशः कथं भवति केवल अखण्डाकारवृत्तिमात्रेण न भवति किन्तु अखण्डाकारवृत्त्युपारूढचैतन्येन प्रपञ्चदाहः भवति यथा सूर्यदीप्तिस्थले भवतु तर्हि वृत्तेः कथं दाहः इति चेत् तत्र उच्यते एवञ्च यथा काष्ठमुपारुह्य ग्रामनगरादिकं दहन् वह्निः दहत्येव तदपि काष्ठं तथा चर्मवृत्तिमुपारुह्य निखिलप्रपञ्चमुन्मूलयन् अखण्डचैतन्यप्रकाशः तन्निवर्तनेऽपि प्रगल्भते इति तन्नाशे न काचिदनुपपत्तिः इदानीं क्वचित् नाम कश्चन दुर्जनः काष्ठे ज्वालां स्थापयित्वा नाम काष्ठस्य ज्वालां स्थापयित्वा सर्वत्र ग्रामं दहति दाहानन्तरं काष्ठमपि तत्रैव त्यजति एवञ्च तत्र किं भवति काष्ठमुपारुह्य ग्रामं दहन् अयं वह्निः अन्ततः किं करोति काष्ठमपि दहत्येव नाम यमुपारुह्य अग्निः ग्रामं ग्रामं तथा दाहेन संयोजितवान् तमेव काष्ठम् अनन्तरं दहत्येव अन्ततो गत्वा दहत्येव किमपि नास्ति इदानीं यमाश्रित्य कार्यं करोति वह्निः तमेव अन्ततो गत्वा दहति यथा तथा यमारुह्य यं वृत्तिविशेषम् आरुह्य ब्रह्मज्ञानं सर्वम् उन्मूलयति तम् आश्रयमपि वृत्तिरूपम् आश्रयमपि अन्ततो गत्वा नाशयति उन्मूलयत्येव आश्रयः इत्युक्तौ प्रतिबिम्बाधारत्वेन आश्रयः इति स्वीकर्तव्यम् अत्र एवञ्च यथा काष्ठमुपार्ह्य ग्रामनगरादिकं दहन् वह्निः दहत्येव तदपि काष्ठं तथा चर्मवृत्तिमुपारुह्य निखिलप्रपञ्चम् उन्मूलयन् अखण्डचैतन्यप्रकाशः तन्निवर्तनेऽपि प्रगल्भते इति तन्नाशे न काचिदनुपपत्तिः अयं पक्षः अवगतः खलु अत्र द्वेधा परिवर्तनं जातं किमिति वृत्त्या अज्ञाननाशो नास्ति किन्तु वृत्त्युपारूढचैतन्येनैव नाशः एवञ्च इदानीं ध्वंसस्य प्रतियोगिजन्यत्वनियमस्यापि भङ्गः नास्ति वृत्तिध्वंसः केन भवति चैतन्येन भवति यथा प्रपञ्चध्वंसः चैतन्येन तथा वृत्तिध्वंसोऽपि चैतन्येनैव भवति अतः अत्र अस्मिन् पक्षे क्लेशो नास्ति अवगतं खलु अग्रे गच्छामो वा कोऽपि सन्देहः वर्तते वा आचार्य अग्रे भवतु अन्ये तु ब्रह्मज्ञानम् अज्ञानस्यैव निवर्तकम् ज्ञानाज्ञानयोरेव साक्षात् विरोधात् प्रपञ्चस्य तु उपादाननाशान् नाशः इति प्रपञ्चान्तर्गतब्रह्मज्ञानस्यापि तत एव नाशः इति वदन्ति केचन किञ्चित् प्रकारान्तरेण एवं वदन्ति इदानीं
विरोधः कयोर्वर्तते ज्ञानाज्ञानयोः खलु एवञ्च ब्रह्मज्ञानेन निखिलप्रपञ्चनाशः न भवति कुतः विरोधाभावात् प्रपञ्चस्य ब्रह्मणश्च विरोधः कः वर्तते ब्रह्मज्ञानस्य ब्रह्मणः इति मास्तु ब्रह्मज्ञानस्य प्रपञ्चस्य च कः विरोधः वर्तते न कोऽपि विरोधः किन्तु ब्रह्मज्ञानस्य ब्रह्म अज्ञानस्य च विरोधः वर्तते आं वा ब्रह्म अज्ञानस्य ब्रह्मज्ञानस्य च समानविषयक ज्ञानाज्ञानत्वेन विरोधः वर्तते अतः ब्रह्मज्ञानेन ब्रह्माज्ञाननिवृत्तौ तदुपादेयस्य निखिलप्रपञ्चस्य उपादाननिवृत्त्या नाशः सम्यक् यथा तन्तुनाशे पटनाशः भवति तथा उपादानभूत अविद्यानाशे निखिलप्रपञ्चनाशः इदानीं निखिलप्रपञ्चान्तर्गततया वृत्तिरपि वर्तते इति कृत्वा सोपादान अज्ञाननाशात् ब्रह्मज्ञानरूपा वृत्तिरपि नश्यति उपादाननाशात् वृत्तिर्नश्यति एवञ्च प्रथमक्षणे ब्रह्मज्ञानं द्वितीयक्षणे अज्ञाननिवृत्तिः तृतीयक्षणे उपादाननाशात् निखिलप्रपञ्चनाशः तस्मिन्नेव क्षणे वृत्तेरपि नाशः इति वक्तव्यम् एवञ्च अन्ये तु ब्रह्मज्ञानम् अज्ञानस्यैव निवर्तकं ज्ञानाज्ञानयोरेव साक्षात् विरोधः ज्ञानाज्ञानयोरेव वर्तते प्रपञ्चस्य तु उपादाननाशात् नाशः एवञ्च प्रपञ्चान्तर्गत ब्रह्मज्ञानस्यापि तत एव नाशः तत एव इत्युक्तौ उपादाननाशादेव नाशः अत्रापि अस्मिन्नपि पक्षे ध्वंसस्य प्रतियोगिजन्यत्व नियमभङ्ग प्रतियोग्यतिरिक्तजन्यत्व नियमभङ्गः नास्ति प्रतियोगिजन्यत्वं नाङ्गीक्रियते खलु अस्मिन् पक्षे न च प्रपञ्चस्य ज्ञान अनिवर्त्यत्वे मिथ्यात्वानुपपत्तिः भवतः अयं क्लेशस्तु आगच्छति ज्ञाननिवर्त्यत्वं मिथ्यात्वं तर्हि इदानीं ज्ञानातिरिक्त निवृत्तिः ह्यः पृष्टं खलु नाशात् नाशः अभावात् अभावोत्पत्तिः इतिवत् इदानीं वक्तव्यं भवति किमिति उपादाननाशात् उपादानध्वंसात् प्रपञ्चध्वंसः इति नाम तत्र एवं वक्तव्यम् आश्रयविरहात् आश्रितस्य नाशः आश्रयः नष्टश्चेत् आश्रितोऽपि नश्यति खलु तथा इदानीं नाशः उक्तः न च प्रपञ्चस्य ब्रह्मज्ञान अनिवर्त्यत्वे मिथ्यात्वानुपपत्तिः इति वाच्यं प्रपञ्चनिवृत्तेः साक्षात् ज्ञानजन्यत्वाभावेपि ज्ञानजन्य अज्ञाननाशजन्यत्वात् परम्परया ज्ञानजन्यत्वं वर्तते नाम ज्ञानप्रयोज्यत्वं वर्तते किमस्ति ज्ञानजन्य अज्ञाननाशजन्यत्वं वर्तते एवञ्च साक्षात् परम्परया वा ज्ञानैकनिवर्त्यत्वं मिथ्यात्वम् इत्यङ्गीकारात् तदेव ज्ञानप्रयुक्त नाशप्रतियोगित्वम् इत्युच्यते ज्ञानप्रयुक्तः यः नाशः तत्प्रतियोगित्वमेव मिथ्यात्वम् प्रकृते ज्ञानप्रयुक्तनाशः साक्षान्नाशो वा भवतु परम्परया नाशो वा भवतु यथा कथञ्चित् ज्ञानप्रयुक्तः नाशः भवेत् तत्प्रतियोगित्वमेव मिथ्यात्वं तत्प्रकृते वर्तते च साक्षात् परम्परया वा ज्ञानैकनिवर्त्यत्वं मिथ्यात्वम् इत्यङ्गीकारात् एवञ्च तत्त्वसाक्षात्कारोदयेऽपि जीवन्मुक्तस्य देहादिप्रतिभासः उपपद्यते प्रारब्धकर्मणा प्रतिबन्धेन तत्त्वसाक्षात्कारोदयेऽपि प्रारब्धकर्म तत्कार्य प्रतिभास अनुवृत्त्या उपादान अविद्यालेशानुवृत्त्युपपत्तेः अज्ञानवत् प्रपञ्चस्यापि साक्षात् ब्रह्मसाक्षात्कार निवर्त्यत्वे नायम् उपपद्यते विरोधिनि ब्रह्मसाक्षात्कारे सति प्रारब्धकर्मणः स्वयमेव अवस्थानासम्भवेन अविद्यालेश निवृत्तिप्रतिबन्धकत्व अयोगात् इदानीं जीवन्मुक्तशास्त्रस्य अर्थवत्वाय इदानीं जीवन्मुक्तः नाम कः तस्य ब्रह्मज्ञानं सञ्जातं ब्रह्मज्ञानवशात् सः मुक्तः जातः वस्तुतः
तथापि प्रारब्धकर्मवशात् सः जीवन्नपि भवति। सः जीवन्नपि अस्ति इत्युक्तौ तस्य देहाद्यनुवृत्तिरस्ति। ब्रह्मज्ञाने सति आविद्यकदेहाद्यनुवृत्तिः कथं स्यात्? ब्रह्मज्ञानेन सर्वस्यापि नाशात् देहादीनां सर्वेषामपि नाशः भवेत्, प्रारब्धकर्मणोऽपि नाशः भवेत्। अतः एवं कल्पनीयं, ब्रह्मज्ञानेन अज्ञानमात्रनाशः, ज्ञानस्य निखिलप्रपञ्चस्य च साक्षात् विरोधो नास्ति। ब्रह्मज्ञानस्य अज्ञानस्यैव साक्षात् विरोधः। एवञ्च ब्रह्मज्ञानोत्पत्त्यनन्तरमपि प्रारब्धकर्मरूपप्रतिबन्धकसत्त्वात् अविद्यालेशस्य अनुवृत्तिर्भवति। नाम अज्ञानं निवर्तते, तथापि तस्य लेशः अनुवर्तते। अविद्यालेशो नाम कः इति चतुर्थस्य आरम्भतः विचारः भवति, तत्रैव पश्यामः। एवञ्च अत्र किमस्ति, ब्रह्मज्ञानेन अविद्यानिवृत्तिर्भवति चेदपि प्रारब्धकर्मरूपप्रतिबन्धवशात् अविद्यालेशानुवृत्तिर्भवति। अविद्यालेशानुवृत्त्या च जीवन्मुक्तानां देहाद्यवस्थानम् उपपद्यते। एवं वक्तव्यं चेत् किं वक्तव्यं? प्रारब्धकर्मणः प्रतिबन्धकत्वं वक्तव्यम्। प्रारब्धकर्मणः प्रतिबन्धकत्वं वक्तव्यं चेत् प्रारब्धकर्मणः ब्रह्मज्ञानस्य च साक्षात् विरोधः न स्यात्। यतः विरोधिनि तत्त्वसाक्षात्कारे सति अनेन प्रतिबन्धः कथं कर्तुं शक्यते? कर्तुं न शक्यते खलु। यदि ब्रह्मज्ञानम् आगतं तर्हि तद्विरुद्धं अदृष्टादिकं सर्वमपि नश्यति, प्रारब्धकर्मापि नश्यति। प्रारब्धकर्म नश्यति चेत् अनेन अज्ञानलेशनिवृत्तौ प्रतिबन्धः क्रियते इति वक्तुं न शक्यते। अवगतं खलु? ब्रह्मज्ञानेन प्रारब्धकर्मणः साक्षात् विरोधाभावात् एवं कल्पना कर्तुं शक्यते। अतः साक्षात् विरोधः न वक्तव्यः। ब्रह्मज्ञानेन अज्ञानस्यैव निवृत्तिः, अज्ञाननिवृत्तौ सत्याम् आश्रयाभावात् आश्रयनाशवत् निखिलप्रपञ्चस्य नाशः इति वक्तव्यम्। तथा सति जीवन्मुक्तशास्त्रमपि उपपद्यते। तदेव विरोधिनि ब्रह्मसाक्षात्कारे सति प्रारब्धकर्मणः स्वयमेव अवस्थानासम्भवेन अविद्यालेशनिवृत्तिप्रतिबन्धकत्व अयोगात्। साक्षात् विरोधे सति प्रारब्धकर्म स्वयमेव स्थातुं न शक्यते, न शक्नोति। प्रारब्धकर्म स्वयमेव स्थातुं न शक्नोति, तर्हि अविद्यालेशनिवृत्तौ प्रतिबन्धं कथं कर्तुं शक्नोति? अतः ज्ञानाज्ञानयोरेव साक्षात् विरोधः। प्रपञ्चेन सह, आविद्यकप्रपञ्चेन सह साक्षात् विरोधो नास्ति इति वक्तव्यम्। इदानीं जीवन्मुक्तशास्त्रं कथञ्चित् उपपादयितुं शक्यते, अन्यथा शास्त्रस्य अप्रामाणिकत्वं स्यात्। जीवन्मुक्तशास्त्रस्य भवतु। एतावत्पर्यन्तं तृतीयपरिच्छेदः समाप्तः। तत्र साधनविषयकः विचारः सम्यक् जातः। इदानीं फलविषयकः विचारः आरभ्यते। भवतु, अग्रे गच्छामि वा? सन्देहाः सन्ति वा? अत्र अद्य पाठे वा पूर्वतनपाठेषु वा यत्र कुत्रापि सिद्धान्तलेशसङ्ग्रहे वा सन्देहाः सन्ति वा? कुत्रापि सिद्धान्तलेशसङ्ग्रहे अग्रे गच्छामि वा अथवा नास्ति आचार्य। अग्रे गच्छामि तर्हि। भवतु। अथ कोऽयम् अविद्यालेशः यदनुवृत्त्या जीवन्मुक्तिः। अविद्यालेशानुवृत्त्या जीवन्मुक्तिः इत्युक्तं खलु। अथ कोऽयम् अविद्यालेशः यदनुवृत्त्या जीवन्मुक्तिः इति इदानीं विचार्यते। अविद्यालेशो नाम कः? आवरणविक्षेपशक्तिमत्याः मूलाविद्यायाः प्रारब्धकर्म वर्तमानदेहाद्यनुवृत्तिप्रयोजकः विक्षेपशक्त्यंशः इति केचित्। नाम किमस्ति, अत्र एकस्मिन्नेव वाक्ये उक्तं। तत्र एवं चिन्तनीयम्, अविद्यायां मूलाविद्यायां शक्तिद्वयं भवति, आवरणशक्तिः विक्षेपशक्तिः इति। ज्ञायते खलु? आवरणं नाम आच्छादनं, विक्षेपः नाम सृष्टिः। एवञ्च आवरणशक्तिः विक्षेपशक्तिः इति शक्तिद्वयं भवति खलु। तत्र ब्रह्मज्ञानेन किं भवति नाम, जीवनदशायां
एतावत्पर्यन्तं प्रारब्धकर्म न नष्टं तदा ब्रह्मज्ञानेन किं भवति आवरणशक्त्यंशः निवर्तते नाम आवरणशक्तिविशिष्ट अज्ञाननिवृत्तिः भवति आवरणशक्तिविशिष्ट अज्ञाननिवृत्तौ सत्यामपि विक्षेपशक्तिविशिष्ट अज्ञानस्य अनुवृत्तिर्भवति प्रारब्धकर्मणा प्रतिबद्धत्वात् एवञ्च विक्षेपशक्तिमात्रविशिष्ट अज्ञानं यद्वर्तते तदेव अज्ञानम् अज्ञानलेशः इत्युच्यते यतः एकः भागः नष्टः आवरणशक्तिः इति भागः नष्टः विक्षेपशक्तिः मात्रम् अवशिष्टम् अतः अत्र अज्ञानलेशः इति तस्य नाम नाम अयम् अभिप्रायः नाम जीवन्मुक्तस्य तदनन्तरं नाम ब्रह्मज्ञानानन्तरं तस्य जीवन्मुक्तस्य आवरणं कुत्रापि न भवति नाम ब्रह्म ज्ञातुं प्रभवति सः सर्वज्ञः एव तथापि यथा पूर्वं देहादीनाम् अनुवृत्त्यर्थं सृष्टिः सर्जनं विक्षेपस्तु अपेक्षते अतः विक्षेपशक्तेः अनुवृत्तिः आवरणशक्तेः निवृत्तिः इति तत्र उच्यते अवगतं खलु इति केचिद् वदन्ति अन्ये तु क्षालितलशुनभाण्डानुवृत्त लशुनवासनाकल्पः अविद्यासंस्कारः इति वदन्ति इदानीं तत्र लशुनं स्थापयित्वा तत्र भाण्डे यत्किञ्चित् पाकः यः कश्चन पाकः कृतः तदनन्तरं तत्सर्वं त्यक्त्वा लशुनभाण्डस्य क्षालनानन्तरमपि तत्र लशुनस्य वासना काचन सा दुर्वासना भवति खलु भवतु दुर्वासना वा सुवासना वा या काचन वासना तत्र अनुवर्तते खलु एवमेव अविद्यायाः ब्रह्मज्ञानेन नाशानन्तरमपि काचन वासना अनुवर्तते अविद्यासंस्कारः इति तस्य नाम अस्य अविद्यासंस्कारस्यैव अविद्यालेशः इति नामान्तरम् अत्र भामतीकाराणाम् अयं पक्षः इति भाति यतः तत्र भावतिकाराणां नाम प्रार्थनाश्लोके भवति तत्र मायाविद्या इत्येव भवति खलु तत्र एवं भवति मायाविद्या द्वितयसचिवस्य प्रभवतो विवर्तायस्येते मायाविद्या वा एवमेव अस्ति इति मन्ये मायाविद्या द्वितयसचिवस्य अनिर्वाच्य सत्यं सत्यम् अनिर्वाच्या विद्या द्वितयसचिवस्य इति तत्र वर्तते तत्र बहूनां भ्रमः भवति अनिर्वाच्या अविद्या च भिन्ना भिन्ना अनिर्वाच्या एवं अविद्यया च उभयसहितः नाम अनिर्वाच्या अविद्या द्वयं यद् वर्तते तत् सचिवः इति अन्वयः इति बहूनां भ्रान्तिः किन्तु अनिर्वाच्यैव अविद्या अविद्यैव अनिर्वाच्य तस्याः अनिर्वाच्यायाः द्वितयम् इत्युक्तौ अविद्या तत्संस्कारश्च एवञ्च अविद्या तत्संस्काररूपद्वितयसचिवस्य इति तत्र प्रार्थनाश्लोके तेषां वर्तते एवञ्च अत्रापि स एव पक्षः इति भाति अत्र दर्शनमात्रेण अवगम्यते अविद्यासंस्कारः अनुवर्तते अविद्यायाः निवृत्तावपि अविद्यासंस्कारः यः वर्तते सः संस्कारः अनुवर्तते स च संस्कारः प्रारब्धकर्म नाशानन्तरं नश्यति इति नाम प्रारब्धकर्मरूपप्रतिबन्धकसत्त्वात् अस्य नाशो न भवति अन्यथा अस्यापि नाशो भवति इति वक्तव्यं भवति एवञ्च क्षालितलशुनभाण्डानुवृत्त लशुनवासनाकल्पः अविद्यासंस्कारः एव अविद्यालेशः इति केचन वदन्ति अवगतं खलु अयं पक्षः अवगतः अत्र महान् वृष्टिः अस्ति अत्र अतः न श्रूयते चेत् पृच्छन्तु अहं पुनः वदामि सम्यक् श्रूयते इत्येव मन्ये दग्धपटन्यायेन अनुवृत्ता मूला विद्यैव इति अन्ये केचन किं वदन्ति इत्युक्तौ अस्माभिः पूर्वं चिन्तितं खलु पटस्य दाहानन्तरमपि तस्य अवस्थाविशेषः तथैव अवतिष्ठते इति नाम अविद्यायाः दाहानन्तरं तस्य अवयवसंस्थानं तथैव दृश्यते तथैव भवति एवमेव अविद्या इत्युक्तं वा न पटस्य दाहानन्तरं पटस्य संस्थानविशेषः अवयवसंस्थानविशेषः तथैव तिष्ठति खलु एवमेव
अविद्यायाः अपि नाशानन्तरं तस्य संस्थानविशेषमात्रम् अवशिष्यते इति चिन्तितम्। स्वरूपेण पूर्वम् अविद्या आसीत्, इदानीम् नाम अवयवसंस्थानं न, तस्य संस्कारावस्थानम्। एवम् उदाहरणं भिन्नं केवलं। दाहानन्तरमपि पटस्य संस्थाविशेषः यथा भवति तथा नाशानन्तरमपि अविद्यायाः संस्थाविशेषः कश्चन भवति। आ, तथा विद्यमान मूलाविद्यैव अविद्यालेशः इति अपरे वदन्ति। भवतु सर्वज्ञात्मगुरवस्तु विरोधि साक्षात्कारोदये लेशतोपि अविद्यानुवृत्ति असंभवात् जीवन्मुक्तिशास्त्रं श्रवणविध्यर्थवादमात्रम्। शास्त्रस्य जीवन्मुक्तिप्रतिपादने प्रयोजनाभावात्। अतः कृतनिधिध्यासनस्य ब्रह्मसाक्षात्कारोदय मात्रेण सविलास सविलास सविला सविलास वासन वासना विद्या निवृत्तिः इत्यपि कञ्चित् पक्षम् आहुः। नाम अत्र एतेषाम् अयम् अभिप्रायः सर्वज्ञात्मगुरूणाम् अयम् अभिप्रायः जीवन्मुक्तशास्त्रम् अर्थवादमात्रम्। नाम जीवन्मुक्ताः सन्ति इति यत्र क्वचित् श्रुतं चेत् अर्थवादमात्रम् इति चिन्त्यता। तत्र जीवन्मुक्तः इत्येव नास्ति। ब्रह्मज्ञानोदये सति अवश्यं तस्य मुक्तिर्भवति। अतः एवं चिन्तनीयं। नाम एवं विभागः कर्तव्यः तत्र। नाम कस्यचित् ब्रह्मज्ञानम् उत्पन्नं चेत् तदीय सर्वा विद्यानाशः जायते। नाम संस्कारेण सह अविद्यानिवृत्तिः भवत्येव। तर्हि देहाद्यनुवृत्तिः कथम् इत्युक्तौ तदस्माकं भ्रान्तिरेव। स्वतः सः मुक्तः, सः इदानीं न जीवति, अस्माकमेव तथा भ्रान्तिः सः चलति इति वा वक्तव्यम्। अथवा तस्य एतावत्पर्यन्तं ब्रह्मज्ञानं न जातं, ब्रह्मज्ञानं आगमिष्यति, तस्य पूर्वच्छायाः एव इदानीं दृश्यन्ते। एवञ्च अन्तिमे मरणकाले एव तस्य ब्रह्मज्ञानम् आगच्छति, तदा सर्वा विद्यानिवृत्तिः इति वा वक्तव्यम्। अवगतम्? एवञ्च जीवन्नेव मुक्तः इति कोऽपि पक्षो नास्ति। सः जीवति अथवा मुक्तो भवति। जीवति मुक्तो भवति च इति अर्धजरतीयन्यायः नास्त्येव इति एते वदन्ति सर्वज्ञात्मा गुरवः। अवगतम्? एवञ्च अविद्यालेशानुवृत्तिः इति न कोऽपि नास्ति इत्ययं पक्षः। अथ केयम् अविद्यानिवृत्तिः इति आगमिष्यति। भवतु अत्र स्थापयामः, इतः श्वः पश्यामः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम्। सा